अथ द्वादशोऽध्यायः। हरिः ओम्। दृशानो रुक्म उर्व्याविद्यौ दुर्मरेखमायुः श्रिये रुचानः। अग्निरमृतो अभवद्वयो बृजदे नन्द्यौ रजनयत्सुरेताः। नक्तोखासा समनसाविरूपे धापयेते शिशुमे कग्गुसमीची। द्यावाक्षामा रुक्मो अन्तर्विभाति देवा अग्निन्धारयन् द्रविणोदाः। विश्वारूपाणि प्रतिमुञ्चते कविः प्रासावीद्भद्रन् द्विपदे चतुष्पदे। विनाकमक्षत्सविताभरिण्योऽनुप्रयाणमुखसो विराजति। सुपर्णोऽसि गरुत्मांस्त्रिवृत्ते शिरोगायतरं चक्षुर्बृहद्रथन्तरे पक्षौ। स्तोम आत्माच्छन्दागुष्यङ्गानि जजुगुखि नाम। सामते तनुर्वामदेव्यञ्जज्ञायज्ञियं पुच्छन्तिष्ण्याः शफाः। सुपर्णोऽसि गरुत्मान् दिवं गच्छ स्वः पत। विष्णोः क्रमोऽसि सपत्नः गायत्रं छन्द आरोह पृथिवीमनुविक्रमसव। विष्णोः क्रमोऽस्यभिमातिहत्रष्टुभन् छन्द आरोहान्तरिक्षमनुविक्रमसव। विष्णोः क्रमोऽस्य रातीयतो हन्ता जागतं छन्द आरोह दिवमनुविक्रमसव। विष्णोः क्रमोऽसि शत्रुयतो हन्तानुष्टुभं छन्द आरोह दिशोऽनुविक्रमस्व। अक्रन्ददग्निस्तनयन्निवद्यौः क्षामहारेरिहद्वीरुदः समञ्जन्नः। सद्यो जज्ञानो विहिमिद्दो अख्यदारोदसी भानुना भत्यन्तः। अग्नेव्यावर्तिन्नभिमानि वृत्तस्वायुखाव्रचसा प्रजयादनेन। संज्ञामेदयार्जापोखेण अग्ने अङ्गिरः शतन्ते सन्त्वावृतः सहस्रन्त उपावृतः। अधापोखस्य पोखेण पुनर्नो नष्टमा कृधि पुनर्नो रयिमा कृधि। पुनरुर्जानिवृतस्व पुनर्घ्न इखायुखा। पुनर्नः पाज्जगुहसः सहर्जानिवृतस्वाग्ने पिन्वस्वधारया। विश्वप्स्न्याविश्वतस्परि अत्वाहारेखमन्तरभूर्ध्रुवस्तिष्ठा विचाचलिः। विशस्त्वा सर्वाभ्यञ्छन्तु मत्वद्राष्ट्रमदिव्रषद। उदुत्तमं वरुणपाशमस्मदवादमं विमध्यमग्श्रधाय। अधाभयमादित्यव्रते तवानागसो अदितये स्याम। अग्रे बृहन्नुखसा मूर्ध्वो अस्तान्निर्जगन्वन्तमसो ज्योतिखागातो। अग्निर्भानुनारुषतास्वङ्ग आजातो विश्वासद्मान्यप्राह। हग्गुसः शुचिखद्वसुरन्तरिक्षसद्धौताभ्येदिखदति धृद्दुरोणसत। नृखद्वरसद्रेतसद्व्योम सदब्जा गोजा ऋतजा अद्रिजा ऋतं बृहत्। सीदत्वं मातुरस्या उपस्थे विश्वान्यग्ने वयुनानि विद्वन्न। मैनान्तपसा मार्चिखा विशोचिरन्तरस्याग्गुशुक्रज्योतिर्विभाहि। अन्तरग्नेरुचात्वमुखायाः सदने स्वे। तस्यास्त्वग्गुहरसातपञ्जातवेदः शिवो भव। शिवो भूत्वा मज्जमग्ने अधोऽसीद शिवस्त्वं। शिवाः कृत्वा दिशाः सर्वाः स्वञ्जोनिमिहासदः। दिवसपरिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः। तृतीयमप्सु नृमणा अजस्रमिन्धान एनञ्जरते स्वाधीः। विद्माते अग्नेत्रे धात्रयाणि विद्माते धाम बिभृता पुत्रा। विद्माते नाम परमङ्गुहा जद्विद्मातमुत्सञ्जत आजगन्थ। समुद्रे त्वा नृमणा अप्स्वन्तर्नृचक्षा ईधे दिवो अग्न ऊधन्न।
तृतीये त्वा रजसि तस्थि वाग्गुसमपामुपस्थे महिखा अवर्धन् अक्रन्ददग्निस्तनयन्निवद्यौः क्षामारेरिहद्विरुदाः समञ्जन् सद्यो जज्ञानोभिः मिद्दो अख्यदारोदसी भानुना भत्यन्तः श्रीणामुदारो दरुणो रयीणां मनीखाणां प्रार्पणः सोमगोपाः वसुः सूनुः सहसो अप्सुराजाभिभात्यग्र उखसामिधानः विश्वस्य केतुर्भुवनस्य गर्भ आरोदसी अप्रेणाज्जायमानः भीडुञ्चिद्रिमभिनत्परायञ्जना जदग्निमयजन्त पञ्च उषिक्पावको अरतिः सुमेधामर्तेऽख्वग्निरमृतो निधायि ईर्तिधूममरुखं बरिभ्रदुच्छुक्रेण शोचिखाद्यामि नक्षन्न दृशानो रुक्म उर्व्याव्यद्यौर्दुर्मरेखमायुः श्रियेरुचानः अग्निरमृतो अभवद्वयो बृजदे नन्द्यौरजनयत्सुरेताः जस्ते अद्य क्रेणावद्भद्रशोचे पूपन् देवघृतवन्तमग्ने प्रतन्नयप्रतरं वस्यो अच्छाभिसुं नन्देव भक्तञ्जविष्ठ आतं भज सौश्रवसेख्वग्न उक्त आभजशस्यमाने प्रियः सूर्ये प्रियो अग्नाभवत्युज्जातेन भिनददुज्जनित्वैः त्वामग्ने जजमाना अनुद्यून् विश्वावसुदधिरेवर्जाणि त्वया सह द्रविणं क्षमानाव्रजङ्गो मन्तमुषिजो विवभ्रुः अस्ताव्यग्निर्नराग्गुसुषेवो वैश्वानररिकिभिः सोमगोपाः अद्वेखेद्या वा पृथिवी हुवेम देवादत्तरयिमस्मे सुवीरम् समिधाग्निन्दुवस्यत घृतैर्बोधयतातिथिम् अस्मिन् हव्याजुहोदन उदित्वा विश्वे देवा अग्ने भरन्तु चित्तिभिः स नो भव शिवस्त्वग्गु सुप्रतीको विभावसुः प्रेदग्निज्योतिखमान्या हि शिवे बिरर्चिभिष्ट्वम् बृहद्बिर्भानुबिर्भासन्माहि गूसीस्तन्वा प्रजाः अक्रन्ददग्निस्तनयन्निवद्यौः क्षामारेरिहद्विरुदाः समञ्जन् सद्यो जज्ञानोभिः मिद्दो अख्यदारोदसी भानुना भत्यन्तः प्रप्रायमग्निर्भरतस्य शरण्वेव्यत्सूर्यो न रोचते बृहद्भाः अभियः पूर्वं प्रेतना सुतस्थौ दीदाय दैव्यो अतिथिः शिवो नः आपो देवीः प्रतिगृह्णीत भस्मै तत्स्योने कृणुद्वग्गु सुरभा उलोके तस्मै नमन्ताञ्जनयः सुपत्निर्मातेव पुत्रं बिभ्रेताप्स्वेन त अप्स्वग्ने सदिष्टवसौखदीरनुरुध्यसे गर्भे सञ्जायसे पुनः गर्भो अस्योखदीनां गर्भो वनस्पतीनां गर्भो विश्वस्य भूतस्याग्ने गर्भो अपामसि प्रसद्य भस्मना जोनिमपश्च पृथिवीमग्ने सग्गुसृज्य मात्रे विष्ट्वन् ज्योतिखमान् पुनरासदः पुनरासद्य सदनमपश्च पृथिवीमग्ने शेखे मातृजथोपस्थेन्तरस्याग्गुशिवतमः पुनरुर्जानिवृतस्व पुनरग्न इखायुखा पुनर्नः पाज्जगुहसः सहर्जानिवृत्तस्वाग्ने पिन्वस्वधारया विश्वप्स्न्याविश्वतस्परि बोधा मे अस्य वचसो जविष्ठमग्गुहिष्टस्य प्रभृतस्य स्वधावः पीयदित्वो अनुत्वो गृह्णादिवन्दारुष्टे तन्वं वन्दे अग्ने सबोधिसूरिर्मघवा वसुपते वसुधावन्न जुयोद्यस्मद्वेखाग्गुसि विश्वकर्मणे स्वाहा
पुनस्त्वादित्या रुद्रावसवः समिन्धतां पुनर्ब्रह्माणो वसुनीतजज्ञैः घृतेन त्वन्तन्वं वर्धयस्व सत्याः सन्तु यजमानस्य कामाः अपेतव्यी च सर्पतातो जेत्रस्थपुराणा जे च नूतनाः अदाद्यमो वसानं पृथिव्या अक्रन्निमं पितरो लोकमस्मै सज्ञानमसि कामधरणं मयि ते कामधरणं भूयात् अग्निर्भस्मास्यग्नेः पुरीखमसि चितस्थपरिचित ऊर्ध्वचिताः श्रयध्वम् अयग्गूसो अग्निर्जस्मिन् सोममिन्द्रः सुतं दधे जठरेऽव्यावशानः सहस्रियं वाजमत्यन्न सप्तिगुससवान् संस्तूयसे जातवेदः अग्ने जत्ते दिविव्रचाः पृथिव्याञ्जदोखदिक्ष्वप्स्वाय जत्र जेनान्तरिक्षमुर्वा ततन्थत्वेखाः सभानुरर्णवो नृचक्षाः अग्ने दिवो अर्णमच्छा जिगास्यच्छा देवां ऊचिखेदिष्ण्याजे जारोचने परस्तात् सूर्यस्य जाश्चावस्तादुपतिष्ठन्त आपः पुरीख्यासो अग्नयाः प्रावणेभिः सजोखसः जुखन्ताञ्जद्नमद्रुहो नमीवा इखो महीः ईडामग्ने पुरुदग्गु सग्गु सनिङ्गोः शश्वत्तमग्गु हवमानाय साध स्यान्नः सूनुस्तनयो विजावाग्ने साते सुमतिर्भूत्वस्मे अयन्ते जो निर्ऋत्वियो जतो जातो अरोचधाः तञ्जानन्नग्न आरोहाथानो वृधयारयिम् चिदसितया देवतयांगिरसवध्रुवासीद परिचिदसितया देवतयांगिरसवध्रुवासीद लोकं प्रेणच्छिदरं प्रेणाथोऽसीदध्रुवात्वम् इन्द्राग्नित्वा बृहस्पतिरस्मिन् यो नावसीखदन्न ता अस्य सुददोहसः सोमग्श्रीणन्ति पृष्णयः जन्मन् देवानां विषस्त्रिक्वा रोचने दिवः इन्द्रं विश्वा अविवृधन् समुद्रव्यजसङ्गिरः रथितमग्गुरथीनां वाजानाग्गुसत्पतिं पतिम् समितग्गु संकल्पेथाग्गु संप्रियौ रोचिष्णु सुमनस्य मानौ इखमूर्जमभिसंवसानौ संब्रह्मणग्गुसि संव्रता समुचितान्याकरम् अग्ने पुरीख्याधिपा भवत्वन्न इखमूर्जन् जजमानाय देहि अग्ने त्वं पुरीख्यो रयिमान् पुष्टिमां असि शिवाः कृत्वा दिशाः सर्वाः स्वञ्जोनिमिह सदः भवतन्नः समनसौ सचेतसा वरेपसौ मा जज्ञग्गु हिग्गुसिष्टं मा जज्ञपतिं जातवेदसौ शिवौ भवतमद्यनः मा तेव पुत्रं पृथिवी पुरीख्यमग्निग्स्वेजो नावभारुखा तां विश्वैर्देवैर्ऋतुभिः संविदानः प्रजापतिर्विश्वकर्मा विमुञ्चतु असुन्वन्तमयजमानमिच्छस्तेन स्येत्यामन्विहितस्कर्स्य अन्यमस्मदिच्छसात इत्यानमो देवि निर्ऋते तुभ्यमस्तु नमः सुते निर्ऋते तिग्मतेजो यस्मयं विचरेता बन्धमेतम् जमेन त्वञ्जम्या संविदानोत्तमेनाके अधिरोहयैनम् जस्यास्ते घोर आसञ्जुहोम्येखां बन्धानामवसर्जनाय जान्त्वा जनो भूमिरिति प्रमन्दते निर्ऋतिं त्वाहं परिवेद विश्वतः जन्ते देवी निर्ऋतिराबबन्धपाशङ्ग्रीवा स्वविचरित्यम्
तन्ते विख्याम्यायुखो न मध्यादधैतं पितुमद्धिप्रसूतः नमो भूत्यै जेदञ्चकार निवेशनः सङ्गमनो वसूनां विश्वारूपाभिचष्टे शचीभिः देव इव सविता सत्यधर्मेन्द्रो नतस्थौ समरे पथीनां शिराजुञ्जन्ति कवयो जुगाभितन्वते पृथक् धीरा देवे कुसुम्नया जुनक्तशिराभियुगा तनुध्वं कृते जो नौवपते हबीजं गिरा च सृष्टिः सबरा असन्नो नेदीय इत्स्रेण्यः पक्वमेयात शुनग्गु सुफालाभ्यगृहन्तु भूमिग्गु शुनङ्कीनाशा अभियन्तु बाहैः शुनासीरा हविखातो शमाना सुपिप्पला ओखधीः कर्तनास्मे घृतेन सीता मधुना समज्जतां विश्वैर्देवैरनुमतामरुद्भिः ऊर्जस्वती पयसा पिन्वमानास्मान् सीते पयसाभ्याववृत्स्व लाङ्गलं पवीरवत्सुषेवग्गु सोमपित्सरु तदुद्वपति गामविं प्रभृव्यं च पीवरीं प्रस्तावद्रधवाहणम् कामं कामदुघे दुक्ष्वमिद्राय वरुणाय च इन्द्रायाश्विभ्यां पूष्णे प्रजाभ्य ओखधीभ्यः विमुच्य ध्वमग्न्या देवयाना अगन्मतमसस्पारमस्य ज्योतिरापाम सजूरब्दो अयवोभिः सजूरुखा अरुणिभिः सजोखसाश्विनादग्गुसोभिः सजूः सूर एतशेन सजुर्वैश्वानर इडया घृतेन स्वाहा जा ओखधीः पूर्वा जाता देवेभ्यस्त्रियुगं पुरा मनैणुबभ्रूणामहग्गुशतं धामानि सप्त च शतं वो अम्बधामानि सहस्रमुतवोरुहः अधा शतक्रतवो जूयमिमं मे अगदं कृतम् ओखधीः प्रतिमोदध्वं पुक्पवतीः प्रसूवरीः अश्वा इव सजित्वरीर्वीरुदः पारैष्णवः ओखधीरिति मातरस्तद्वो देवीरूपब्रुवे सनेयमश्वङ्गाम्बास आत्मानन्तवपूरुख अश्वत्थेवो निखदनं पर्णेवो वसत्कृता गोबाज इत्किला सथ जत्सनवधपूरुखं जत्रौखधीः समुग्मतराजानः समिताविव विप्राः स उच्यते भिखग्रक्षोहामीव चातनः अश्वावती गुसोमावती मूर्जयन्ती मुदोजसम् आवित्सि सर्वा ओखधीरस्मा अरिष्टतातये उच्छुक्मा ओखधीनाङ्गावो गोष्ठादिवेरते धनग्गुसनिख्यन्तीनामात्मानन्तवपूरुख इःकृतिर्नाम वो माताथो जूयग्गुस्थनिःकृतिः शिराः पतत्रीणि स्तनजदामयति निःकृथ अतिविश्वाः परिष्ठास्तेन इव व्रजमक्रमुः ओखधीः प्राचुच्य वृज्जत्किञ्च तन्वोरपः जदिमाव्याजयन्नहमोखधीरे हस्त आदधे आत्मा जक्ष्मस्य नश्यति पुरा जीवग्रे भोजधा जस्यौखधीः प्रसर्पधाङ्गमङ्गं परुः ततो जक्ष्मं विबादद्वग्रो मध्यमशीरिव साकं जक्ष्मप्रपतचाखेण किकिदीविनां साकं वा तस्य द्राज्या साकं नश्यनिहाकया अन्यावो अन्यामवत्वन्यान्यस्या उपावत ताः सर्वाः संविदाना इदं मे प्रावतावचः जाः फलिनिर्जा अफला अपुक्पाजाश्च पुक्पिणीः
बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वग्गुहसः मुञ्चन्तु मा शपथ्यादधो वरुण्यादुत अधो जमस्य पड्वीषात् सर्वस्माद्देवगल्बिखाद अवपतन्तीरवदन्ति व ओखदयस्परि जञ्जीवमश्नवामहैन सरिख्यातिपूरुखः जा ओखदीः सोमराज्ञिर्बह्वीः शतविचक्षणाः तासामसि त्वमुत्तमारङ्कामाय षड्गुहृदे जा ओखदीः सोमराज्ञिर्विष्ठिताः पृथिवीमनु बृहस्पतिप्रसूता अस्यै सन्दत्तभिर्जम् जाश्चेदमुपशृण्वन्ति जाश्च दूरं परागताः सर्वाः सङ्गत्य विरुधोऽस्यै सन्दत्तभिर्जम् मावोरिखत्खनिता जस्मै चाहङ्खनामिवः द्विपाच्चतुःपादस्माकग्गु सर्वमस्त्वनातुरम् ओखदयः समवदन्त सोमेन सह राज्ञां जस्मै कृणोति ब्राह्मणस्तग्गुराजन् पारयामसि नाशयित्री बलासस्यारे शश उपचितामसि अधोषतस्य जक्ष्माणां पाकारो रसिनाशनी त्वाङ्गन्धर्वा अघनं स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखदे सोमो राजा विद्वान्यक्ष्मादमुच्यत सहस्वमे अरातिः सहस्वप्रीतनायतः सहस्व सर्वं पाप्मानग्गु सहमानस्योखदे दीर्घायुस्त ओखदे खनिता जस्मै च त्वाखनाम्यहम् अथो त्वं दीर्घायुर्भूत्वा शतबलिशाभिरोहतात त्वमुत्तमास्योखदे तव वृक्षा उपस्थयः उपस्थिरस्तु सोऽस्माकञ्जो अस्मां अभिदासति मामाहिग्गुसिज्जनिता जहा पृथिव्या जोवादिवग्गु सत्यधर्मव्यानट तश्चापश्चन्द्राः प्रथमो जजानकस्मै देवाय हविखाविधेम अव्यावर्तस्व पृथिवी यज्ञेन पयसा सह वपान्ते अग्निरिखितो अरोहत अग्ने जत्ते शुक्रं जच्चन्द्रं जत्पूतं जच्च जज्ञियम् तद्देवेभ्यो भरामसि इखमूर्जमहमित आदमृतस्य जोनिं महिषस्य धाराम् आमा गोखुब्विषत्वा तनूखुजहामि सेदि मनिराममीवम् अग्ने तव शरवोभयो महिभ्राजन्ते अर्चयो विभावसो बृहद्बानो शवसाभ्याजमुख्यं दधासि दाशुखे कवे पावकवृच्चाः शुक्रवृच्चा अनूनवृच्चा उदीयरेखि भानुना पुत्रो मातराव्यचरन्नुपावसि प्रणक्षिरोदसी उभे ऊर्जो न पाज्जातवेदः सुषस्तिभिर्मन्दस्वधीतिभिरेहितः त्वे इखाः सन्ददुर्भूरिवर्पश्चितरो तयो वामजाताः इरज्जन्नग्ने प्रथयस्वजन्तुभिरस्मे रायो अमर्त्य सदरे शतसि वपुहो विराजसि प्रणक्षिसानसिङ्क्रतुम् इह कर्तारमध्वरस्य प्रचेत संशयन्तगुराधसोमः रातिं वामस्य सुभगां महीमिखं ददासि सानसिगुरयिम् ऋतावानं महिखं विश्वधरिषदमग्निगुसुम्ना यदधिरे पुरोजनाः श्रुत्कर्णग्गुं सप्रथस्तमन्त्वा गिरा दैव्यं हानुखाजुगा आप्यायस्वसमेतु ते विश्वतः सोमवृष्ण्यम् भवाब्बाजस्य सङ्गथे सन्ते पयाग्गुसि समुजन्तु वाजाः संवृष्ण्यन्यभिमातिखाः आप्यायमानो अमृताय सोमदिविश्रवाग्गुसित्तमानि दिक्व
आप्यायस्वमदिन्तमसोमविश्वेभिरग्गुषुभिः भवानः सप्रधस्तमः सखावृधे आते वत्सो मनोजमत्परमाच्चित्सदस्थाद अग्नित्वां कामया गिरा तुभ्यन्ता अङ्गिरस्तमविश्वाः सुक्षितयः पृथक् अग्ने कामाय जेमिरे अग्निः प्रिये क्षुधाम सुकामो भूतस्य भव्यस्य सम्राडे को विराजति हरिः ॐ मयि गृह्णामि।